वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। सरदा सरदाम्भोजा वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। वागर्धाविव सम्पृक्तौ वागर्ध प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ओं गं गणपतये नमः। सद्गुरवे नमः। శ్రీమహాసరస్వత్యై నమః। శ్రీమాత్రే నమః। ఓం నమః శివాయ. శివానందలహరి. నేడు మనం కేటాయించుకున్నటువంటి 9 శ్లోకాలు కూడా 19 నుంచి 27వ శ్లోకం వరకు చెప్పుకోవడానికి ప్రయత్నం చేద్దాం. दुराशा भूयिष्ठे दुरधिप गृहद्वार घटके दूरं ते संसारे दुरित निलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत्तव शिवकृतार्थाः खलु वयम्। श्रीमात्रे नमः। ओं नमः शिवाय। सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशा शाखा स्वटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदय कपिमत्यन्तचपलम् दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो। श्रीमात्रे नमः। ओं नमः शिवाय। धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवस सन्मार्गघटितां स्मरारे मच्चेतः स्फुटपटकुटीं प्राप्य विशदां जयस्वामिन् सेत्या सह शिवगणैः सेवित विभो। श्रीमात्रे नमः। ओं नमः शिवाय। प्रलोभाद्यैरर्धाहरणपरतन्त्रोधनिगृहे प्रवेशोद्युक्तः संभ्रमति बहुधा तस्करपते इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपाम्। श्रीमात्रे नमः। ओं नमः शिवाय। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि
वहन् पक्षिमृगताम् अदृष्ट्वा तद्भेदं कथमिह सहे शङ्कर विभो। श्रीमात्रे नमः। ओम नमः शिवाय। कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् सिंहोरग्रे स्फुटघटित मूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः। श्रीमात्रे नमः। ओम नमः शिवाय। स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केळीभिर्मदकलमहोक्षस्य ककुदी स्थितं नीलग्रीवं त्रिनयनम् उमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं खण्डपरशुम्। श्रीमात्रे नमः। ओम नमः शिवाय। कदा वा त्वां दृष्ट्वा गिरिशतव भव्याङ्घ्रियुगळम् गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्राय स्फुटजलज गन्धान् परिमलान् अलाभ्यां ब्रह्माद्यैर्मुदमनुभविष्यामि हृदये। श्रीमात्रे नमः। ओम नमः शिवाय। करस्थे हेमाद्रौ गिरिसनिकटस्थे धनपतौ गृहस्थे स्वर्भुजामर सुरभिचिन्तामणिगणे शिरस्थे सीतां सौचरणयुगलस्थे अखिलशुभे कमर्धं दास्येऽहं भवतु भवदर्धं मम मनः। श्रीमात्रे नमः। ओम नमः शिवाय। सद्गुरवे नमः।